हरिओं गुरुदेव गुरुसंपूज्य तेजोमयानंदस्वामिनः पादपांशुभिः पवित्रीकृतः अयं तिरुवनन्तपुरनगरे कुन्नुम्पुरस्थ चिन्मय विद्यालयः तस्य पादपद्मेषु अस्माकं शतकोटि प्रणामः नमः परमऋषिभ्यो नमः परमऋषिभ्यः ऋषिसंस्कृतिरेव भारतसंस्कृतिः अद्यतनीययुगे भगवद्गीता ज्ञानयज्ञः अस्याः आर्षभारतसंस्कृतेः प्रतिष्ठापनाय अनिराकरणीयाः तदर्थं सततं यततमानस्य महर्षेः चिन्मयानन्दस्य नाम्नि प्रदितायाम् अस्यां संस्थायां गुरुः दीपज्वाला इव नितरां प्रकाशते पञ्चदशाधिकनवदशशततमे मध्यप्रदेशे लब्धजन्मः सः प्राथमिकशिक्षानन्तरं भौतिकविज्ञानशास्त्रे उच्चतरशिक्षम् अपि प्राप्तवान् चिन्मयानन्दस्वामिनः ज्ञानयज्ञैः आकर्षितः सान्दीपनी साधनालये प्रविष्टस्य तस्य साधनायात्रा इतपर्यन्तम् अनस्यूतम् अनवरतम् प्रचलति पूज्यगुरुदेवस्य महासमाधिप्राप्त्यनन्तरं सप्तदशाधिकद्विसहस्रपर्यन्तं चिन्मयाविश्वम् इति विश्वविख्यातसंस्थायाः नेत्रस्थाने अवरोधितेन तेन गुरुणा अनेन ज्ञानयज्ञैः प्रभाषणैः सेवनकर्मणा च स्वशिष्येभ्यः अनुयातृभ्यः समस्तजनेभ्यः तेजोराशिः सहस्रदेदितिः इव ऊर्जदायकः वर्तते षोडशाधिकद्विसहस्रतमे भारतसर्वकारः पद्मपुरस्कारेण तं विभूषयन् स्वयं कृतकृत्याः अभवत् इदानीं समर्पयते अमरभारती संस्कृतसभा प्रणीतं जन्मदिनगीतं गुरुपादयोः विश्वं चिन्मयस्वरूपं तत्प्रेरकं तेजोमयं भारतवंशं गीतास्पन्दनं स्वरूपचक्षुषा आयुरारोग्यसौख्यं स्वजन्मनियोगपूर्तये धन्यवादः।